देवं मित्रधैर्नोऽस्तु अनुराधानमिषावर्धयन्तः शतञ्जीवेम शरदस्तमीराः ॐ भूः भुवः सुवः ॐ ब्राह्मणेष्वमृतकं हिदम् अनो सतीशेषि प्रोक्षक स्वामिवारि మీద మీ మీద దగ్గరున్న వారి మీద తేన దేవా పవిత్రేణ ఆత్మానం ప్రదేశదా తేన శాస్త్రధారేణ प्राजावत्यं पवित्रं शुद्धोद्यमगुम्यहन्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुनीमहे इन्दस्वनीति सहमा पुनादो सोमस्मस्त्यावरणस्वमेच्छा यमो राजा प्रवाभिपुनादमा जातवेदा मोर्जयत्या पुनादो सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहे तेजस्विनामधीनस्तवामिद्विषावहे ओम शांति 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 राज्यादिशदेवार्पितो माध्ययत्तां दक्षिणायां दिशमासां पितरो माध्ययत्तां प्रतीक्षां दिशदः पशवो माध्ययत्तां उदीच्यां दिश्चाप औषधयो वनस्पतयो माध्ययत्तां मूर्धायां दिशेऽग्निः संवत्सरो यज्ञपधर्माध्ययत्ताम् అయిపోయిందా ओम इति श्री वैष्णवैः ब्राह्मणेभ्यः नाना गोत्रेभ्यः नाना नामभ्यः कर्मण पुण्याः वाचन मंत्र जप दक्षिणा इदमानस्य मनसोत्साह प्रमिते हिरण्यं तुभ्यमहं संप्रददे नमः कर्मण पुण्याः वाचन फल समृद्धिरस्तु अन्य अक्षत पुष्पाలు తీసుకోండి ओम इदं विष्णुर्विचक्रमे त्रेधानदेवदं समूढमस्य वागुं सुरे सक्त्वं विवदित उना पुनन्तो यत्र धीरा मनसा वाचमग्रदा अत्र सखाय सख्यान जानते भद्रेशां लक्ष्मीर्निहिताधिवाचे ओम भूर्भुवस्सुवः अस्मिन् मूर्तिं श्रीभूसमेत वेंकटेश्वर स्वामी देवता आवाहयामि स्थापयामि पूजयामि स्वामी पादाల దగ్గర అమ్మవారి పాదాల దగ్గర వేసి నమస్కారం చేసుకోండి అన్న మీరు కూడా వేసేసేయండి स्थापयामि पूजयामि अन्न इदम